तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्द्रं विशुलुम्बुवं पद्मकोशप्रदेकातकं हृदयं दाप्यतोमुखम् अतो निष्ट्यामि तस्यान्तेनाभ्यां वरतिष्ठति ज्वालमालाकुलम्भादि विश्वस्यायतनं महते सन्ततं शिलाविस्तुलं भक्त्यागोष्ठनिपं पश्यान्ते सितरकुम्भात् सभोविं विश्वतो वृत्तात्यादिष्टदशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यत्सभव्यं ताम्रदत्तस्येषा नो यदन्नेनातिरोहादि एतावानस्य महिमातो ज्यायांस्तपुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धवते पुरुषः पादोऽस्येहावत्पुनः तदा विश्वन्यक्रामत्साशनाशने अभि तस्माद्विरालाजायत विराजोऽधिपुरुषः तदादोऽद्यायत्यतपश्चाद्भूमतो परः पुरुषेण हविषा देवा यज्ञमदन्त सन्तोऽस्यासीदाज्यं ग्रीष्म इत्मस्सरत् पुरुषस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत स्वाहा चन्द्रमामनासो जातः सक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुराजायत स्वाहा नाभ्या आसीदन्तरिक्षं शेष्णोऽद्यो समावर्तत पद्भ्यां भूमर्तशस्रोत्रातथा लोकान् आकल्पयन् स्वाहा सप्तास्यासन् परधयस्त्रसप्तसमितः कृताः देवायत्यज्ञं तन्वाना अपध्नन् पुरुषं वशं स्वाहा यज्ञेन यज्ञमाजन्त देवास्तानि धर्माणि प्रथमान्या आसन्
Thank you.